श्रीशनिकवचं चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीष्मदृष्टं च नीलाङ्गम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नेऽलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलकृत्रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्गृहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्ता सर्वान् कामान् अवाप्नुयात् इहलोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीष्मदृष्टं च नीलाङ्गम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नेऽलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलकृत्रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्गृहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्ता सर्वान् कामान् अवाप्नुयात् इहलोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीष्मदृष्टं च नीलाङ्गम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नेऽलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलकृत्रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्गृहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान्
जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्ता सर्वान् कामान् वाप्नुयात् इहलोके सुखी भूत्वा पठेन्मुक्तो भविष्यति चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीष्मदृष्टं च नीलाङ्गम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नेऽलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगृध्रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्गृहगणोत्तमं शनैश्चरः शिरो रक्षेन्मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्ता सर्वान् कामान् वाप्नुयात् इहलोके सुखी भूत्वा पठेन्मुक्तो भविष्यति चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीष्मदृष्टं च नीलाङ्गम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नेऽलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगृध्रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्गृहगणोत्तमं शनैश्चरः शिरो रक्षेन्मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्ता सर्वान् कामान् वाप्नुयात् इहलोके सुखी भूत्वा पठेन्मुक्तो भविष्यति चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीष्मदृष्टं च नीलाङ्गम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नेऽलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगृध्रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्गृहगणोत्तमं शनैश्चरः शिरो रक्षेन्
मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्ता सर्वान् कामान् वाप्नुयात् इहलोके सुखी भूत्वा पठेन्मुक्तो भविष्यति चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीष्मदृष्टं च नीलाङ्गम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नेऽलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगृत्रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्गृहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्ता सर्वान् कामान् वाप्नुयात् इहलोके सुखी भूत्वा पठेन्मुक्तो भविष्यति चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीष्मदृष्टं च नीलाङ्गम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नेऽलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगृध्रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्गृहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्ता सर्वान् कामान् वाप्नुयात् इहलोके सुखी भूत्वा पठेन्मुक्तो भविष्यति चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीष्मदृष्टं च नीलाङ्गम्बरभूषणं
नीलमाल्यानुलेपं च नीलरत्नेऽलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगृध्रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्गृहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्ता सर्वान् कामानवाप्नुयात् इहलोके सुखी भूत्वा पठेन्मुक्तो भविष्यति चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीष्मदृष्टं च नीलाङ्गम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नेऽलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगृध्रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्गृहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्ता सर्वान् कामानवाप्नुयात् इहलोके सुखी भूत्वा पठेन्मुक्तो भविष्यति चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीष्मदृष्टं च नीलाङ्गम्बरभूषणं नीलमाल्यानुलेपं च नीलरत्नेऽलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगृध्रथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्गृहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि
पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्ता सर्वान् कामानवाप्नुयात्। इहलोके सुखी भूत्वा पठेन्मुक्तो भविष्यति।